नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी मितमूल्ये वेगयुक्तानि आभ्यन्तरविमानसेवनानि इति आशयमुद्घोष्य केरळराज्ये एकः नूतनः विमानयात्रासङ्घः अपि प्रवृत्तिपथम् आयाति। कोळिकोड सिटी बैंक MVR कैंसर सेंटर प्रभृति स्थापनानाम् अध्यक्षः श्री विजयकृष्णन् महोदयः एव सहकारिमेखलायाम् ईदृश नूतनपद्धतिः आविष्करोति। कोच्चिन् अन्ताराष्ट्र सियाल विमानसङ्घमातृकाद्वारा सङ्घं रूपीकृत्य प्रथमघट्टे 2 विमाने भाटकीरूपेण सम्पाद्य नेडुम्बाश्शेरी अन्ताराष्ट्र विमानपत्तनस्थानं केन्द्रीकृत्य करिपूर कण्णूर मैंगलूर मधुरा बैंगलूर कोयम्बत्तूर चेन्नई विमानपत्तनस्थानानि परस्परं सम्बन्ध्य एव यात्रा करिष्यतीति सः प्रास्थौत्। कोक् केरळम् इति नाम्नी एव अस्य सङ्घः प्रवर्तितुं पद्धत्यर्थं सहकारिमेखलायां मुख्यमंत्री श्री VD सतीशन् महोदयः अध्यक्षः, सहकारिमन्त्री उपाध्यक्षरूपेण च सङ्घः रूपीकरिष्यति। प्रथमघट्टे 2 विमाने ततः परं 6-7 विमानानि च अम्बरे डयेरन्। प्रारम्भघट्टे च 200 कर्मकराणाम् अवसराः अपि लभन्ते। भारतराष्ट्रे तुरंग भूगर्भ रथ्या विकासार्थं 14 कोटी रूप्यकाणां पद्धतिः केन्द्र सर्वकारः आविष्करोति। दक्षिण दिल्ली राज्ये वसंतकुंज मार्गात् आरभ्य द्वारका एक्सप्रेस राजवीधिं परस्परं सम्बन्ध्य 8.1 किलोमीटर दूर भूगर्भरथ्याः एव विभावनं कुर्वन्ति। उत्तरप्रदेशराज्ये 34 देशीयरथ्या कानपूर प्रभृति कब्राई देशं यावत् दैर्घ्ययुक्तायाः रथ्यायाः निर्माणार्थं च अनुमतिम् अदात्। धन्यवादः।